नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः तस्मै श्रीगुरवे नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ಹರಿ ಓಂ ಎವ್ರಿ ಅಂಡ್ ವೆಲ್ಕಮ್ ಟು ಅನದರ್ ಸೆಷನ್ ಆಫ್ ಗೀತಾ ಯೋಗ ಎಲ್ಲರಿಗೂ ಸ್ವಾಗತ ಇವತ್ತು ಅರವತ್ನಾಲ್ಕು ಅರವತ್ತೈದು ಅರವತ್ತಾರು ಕಲ್ಯಾಣ ರಾಗ ರಾಗ ದ್ವೇಷ ದ್ವೇಷ ತು विषया विषया इंद्रिय इंद्रिय चरण, चरन आत्म आत्मश्य वश्य विधेय विधेय आत्मा आत्मा प्रसाद प्रसाद अधिगच्छति अधिगच्छति रागद्वेषवियुक्तैस्तु रागद्वेषवियुक्तैस्तु विषयान् इन्द्रियैश्चरन् विषयान् इन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादमधिगच्छति रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् रागद्वेषवियुक्तैस्तु न्द्रियैश्चरन् आत्मवशयात्मा अधिगच्छति आत्मवश्यैर्विधेयात्मा प्रसादम् अधिगच्छति रागद्वेषवियुक्तैस्तु विषयान् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति रागद्वेषवियुक्तैस्तु विषयान् इन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा ಪ್ರಸಾದಂ ಪ್ರಸಾದಿ ಆದರೆ ರಾಗದ್ವೇಷಗಳಿಂದ ಬಿಡುಗಡೆಯನ್ನು ಹೊಂದಿ ತನ್ನ ವಶದಲ್ಲಿರುವ ಇಂದ್ರಿಯಗಳಿಂದ ವಿಷಯಗಳನ್ನು ಅನುಭವಿಸುತ್ತಿರುವ ಸಮಚಿತ್ತವುಳ್ಳ ಮನುಷ್ಯನು ಪ್ರಸನ್ನತೆಯನ್ನು ಹೊಂದುವನು ಸರ್ವ ಸರ್ವ ದುಃಖಾನಾಂ ದುಃಖಾನಾಂ ಹಾನಿ ಹಾನಿ ಅಸ್ಯ अस्य उपजायते उपजायते प्रसन्न प्रसन्न चेतसः चेतसः हि हि आशु आशु बुद्धिः बुद्धिः परियवतिष्ठते परियवतिष्ठते प्रसादे सर्वदु खानाम् प्रसादे सर्वदुःखानाम् हानिरस्योपजायते हानिरस्योपजायते प्रसन्नचेतसो ह्यासु प्रसन्नचेतसो ह्यासु प्रसन्न बुद्धिः पर्यवतिष्ठते पर्यवतिष्ठते प्रसादे सर्वदुःखानाम् हानिरस्योपजायते प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः ेतसो ह्यासु बुद्धिः पर्यवतिष्ठते प्रसादे सर्वदुःखाना आनिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते प्रसादे सर्व दुखानाम हानिरस्यो पजायते प्रसन्नचेतसो ख्याशु बुद्धिपर्यवतिष्ठते। By divine grace comes the peace in which all sorrows end, and the intellect of such a person, of tranquil mind. ಸೋನ್ ಬಿಕಮ್ಸ್ ಫಾರ್ಮ್ಲಿ ಎಸ್ಟಾಬ್ಲಿಷ್ಡ್ ಇನ್ ಗಾಡ್ ಪರಮಾತ್ಮನ ಅನುಗ್ರಹದಿಂದ ಎಲ್ಲ ದುಃಖಗಳು ಕೊನೆಗೊಳ್ಳುವ ಶಾಂತಿಯು ಬರುತ್ತದೆ ಮತ್ತು ಶಾಂತ ಮನಸ್ಸಿನ ವ್ಯಕ್ತಿಯ ಬುದ್ಧಿಯು ಶೀಘ್ರದಲ್ಲೇ ದೇವರಲ್ಲಿ ದೃಢವಾಗಿ ನೆಲೆಗೊಳ್ಳುತ್ತದೆ न न अस्ति अस्ति बुद्धिः बुद्धिः अयुक्तस्य अयुक्तस्य न न च च अयुक्तस्य अयुक्तस्य भावना भावना न न च च अभावयतह अभावयतह शान्तिः शान्तिः अशान्तस्य अशान्तस्य कुतः कुतः नास्ति बुद्धिरयुक्तस्य नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न तस्य भावना न चाभावयतः शान्तिर् न चाभावयतः शान्तिर् अशान्तस्य कुतः सुखम् अशान्तस्य कुतः सुखम् नास्ति बुद्धिरयुक्तस्य न चायुक्त तस्य भावना नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिर् अशान्तस्य कुतः सुखम् न चाभावयतः शान्तिर् अशान्तस्य कुतः सुखम् नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिर् अशान्तस्य कुतः सुखम् नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः But an undisciplined person who has not controlled the mind and senses can neither have a resolute intellect nor steady contemplation on God. For one who never unites the mind with God, there is no peace. And how can one who lacks peace be happy? ಆದರೆ ಮನಸ್ಸು ಮತ್ತು ಇಂದ್ರಿಯಗಳನ್ನು ನಿಯಂತ್ರಿಸದ ಅಶಿಸ್ತಿನ ವ್ಯಕ್ತಿಯು ದೇವರ ಬಗ್ಗೆ ದೃಢವಾದ ಬುದ್ಧಿ ಅಥವಾ ಸ್ಥಿರವಾದ ಚಿಂತನೆಯನ್ನು ಹೊಂದಲು ಸಾಧ್ಯವಿಲ್ಲ ದೇವರೊಂದಿಗೆ ಮನಸ್ಸನ್ನು ಎಂದಿಗೂ ಒಂದುಗೂಡಿಲ್ಲವೋ ಅಂತಹವನಿಗೆ ಶಾಂತಿ ಇಲ್ಲ ಮತ್ತು ಶಾಂತಿ ಇಲ್ಲದವನು ಹೇಗೆ ತಾನೇ ಆನಂದವಾಗಿರಬಹುದು ಓ ಸದ್ಗಮಯ ತಮಸೋಮ ಜ್ಯೋತಿರ್ಗಮಯ ಮೃತ್ಯೋರ್ಮ ಅಮೃತ ಗಮಯ ॐ शान्ति शान्तिः शान्ति मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ता भवन्तु हरिः ओं तत्सत् श्रीगुरुभ्यो नमः सर्वं श्रीकृष्णार्पणमस्तु हरि ओं यू एव्रिवन् फोर् जय्निङ्ग् टुडे हरि ओं